वाग्देवता ऋषयः। अनुष्टुप् छन्दः। श्रीललितापराभट्टारिका महात्रिपुरसुन्दरी देवता। ऐं बीजं। क्लीं शक्तिः। सौः कीलकं। मम चतुर्विधफलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत्परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमिच्छामि।